मनोनिवृत्तिः परमोपशान्तिः सा तीर्थवर्या मणिकर्णिका च। मनोनिवृत्तिः परमोपशान्तिः सा तीर्थवर्या मणिकर्णिका च। ज्ञानप्रवाह विमलादिगङ्गा सा काशिकाहम्। निजबोधरूपा यस्यामिदं कल्पितमिन्द्रजालं चराचरं भाति मनोविलासं। सच्चित्सुखैका परमात्मरूपा सा काशिकाहं निजबोधरूपा। कोशेषु पञ्च स्वदिराजमाना बुद्धिर्भवानी प्रतिदेहगेहं साक्षी शिवः सर्वगतोऽन्तरात्मा सा काशिकाहं निजबोधरूपा। काश्यां हि काशते काशी सर्वप्रकाशिका सा काशी विदिता। सा काशी विदिता येन तेन प्राप्ता हि काशिका। काशीक्षेत्रं शरीरं त्रिभुवनजननी व्यापिनी ज्ञानगङ्गा। भक्तिः श्रद्धा गयेयं निजगुरु चरणध्यानयोगः प्रयागः विश्वेशोऽयं तुरीयः। सकलजनमनः साक्षिभूतोऽन्तरात्मा देहे सर्वं मदीये यदि वसति पुनस्तीर्थ मन्यत्किमस्ति इति श्रीमत्परमहंस परिव्राजकाचार्य श्रीगोविन्द भगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ काशीपञ्चकं सन्मङ्गलानि भवन्तु।